श्री गुरुभ्यो नमः। मूकपञ्चशती आर्यशतकं 35 to 38. 35. ऊरीकरोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पम् उचितखेलनम् ऊर्वीधर वंश सम्पदुन्मेषम्. 36. अंकुरितस्तनकोरकम् अंकालङ्कारमेघच्युतपातेः आलोके महिकोमलम् आगमसंलापसारयाथार्थ्यम्. 37. पुञ्जितकरुणमुदञ्चिते सिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम्. 38. लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायाम्. ऊरीकरोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पम् उचितखेलनम् ऊर्वीधरवंशसम्पदुन्मेषम् अंकुरितस्तनकोरकम् अंकालङ्कारमेघच्युतपातेः आलोके महिकोमलम् आगमसंलापसारयाथार्थ्यम्. पुञ्जितकरुणमुदञ्चिते सिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम्. लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायाम्.